नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये प्रतीक्षमाणायाः अतिवेग रैल्यानपद्धत्याः DPR सज्जीकर्तुं दिल्ली मेट्रो रैल्यानसङ्घस्य उत्तरदायित्वं लब्धमिति मेट्रोमान् श्रीधरन् प्रस्तौति स्म। अनन्तपुरी रैल् निस्थानात् आरभ्य कण्णूर्देश रैल् निस्थानं यावत् एकघण्टायां 200 किलोमीटर् वेगेन सञ्चरन्तः यानस्य आभ्यन्तरे 22 निस्थानकेन्द्राणि भवन्तीति सः प्रस्तौत्। यात्रासमयश्च सपादत्रिवादनं च भवति। केरळराज्यस्य अनन्तपुरी नेडुम्बाश्शेरी करिप्पूर् प्रभृतीनि 3 विमानपत्तनानि सम्बन्धीकृत्य एव नूतन रैल्मार्गः। पद्धत्याः आहत्य व्ययानि 1,00,000 कोटि रूप्यकाणि च। अतिवेगरैल्यानसम्बन्धिनि चर्चा विवरणानि माध्यमद्वारा श्री ई श्रीधरन् महोदयः पोन्नानीदेशे स्ववसत्यां समागते पत्रसमारोहे न्यवेदयत्। केन्द्र रैल् मन्त्री श्री अश्विनी वैष्णव महोदयः अस्य DPR सज्जीकरणाय निर्दिष्टवान् इति च सः प्रस्तौत्। विഴിഞ്ഞം अन्ताराष्ट्र नौनिस्थानस्य द्वितीयघट्टस्य प्रवर्तनानां निर्माणोद्घाटनं शनिवासरे मुख्यमन्त्री श्री पिणराई विजयन् महोदयः निरवहत्। नौनिस्थानात् आयातनिर्यातकर्माणि साधयन्तः यक्सिं वस्तु सेवनानि ദേശീയപാത ഉപമാർगे निर्मितायाः नूतन नौनिस्थानरथ्यायाः उद्घाटनं च सः निरवहत्। प्राथमिकतले पद्धत्यर्थम् अदानी संघः 8,000 कोटि रूप्यकाणि व्ययीकृतानि आसन्। द्वितीयघट्टे च 10,000 कोटि रूप्यकाणि व्ययीकरिष्यन्ति। आहत्य 18 कोटि रूप्यकाणि एव एतदर्थम् अदानी संघस्य निक्षेपः। धन्यवादः।